नाम नक्षत्र जातस्य सकल सकुटुंबाः क्षेमस्थैर्य धैर्य अभय आयुरार्गुर्ध्यर्थं जन्म नक्षत्रः जन्मराशात् नाम नक्षत्रां संभवितां सकला दुष्टारिष्टं पीडा परिहारार्थं इह जन्मानि जन्मान्तरेषोः अताः श्रे उत्तरभाद्रपदाः नक्षत्र जातस्य मीन राशिः सुनीतः इति नाम्नाः रेवणी नक्षत्र जातस्य वृषभ राशिः पवन नामधेयस्य भरणी नक्षत्र मेष राशिः जातवेदस्याः इति सकल सकुटुंबानां लोके इति गोत्र काश्यप गोत्रोद्भवस्य मताः श्रेः लोकेश नामधेयस्य मताः श्रेः भरणी नक्षत्राः मेष राशिः जातवेदस्याः सहस्री धर्मकान्त्याना लक्ष्मी इति नामधेयस्य मताः मेषराशि नक्षत्र जातस्य पुत्रस्य निखिल नामधेयस्य भूमिका इति पितृका नामधेयस्य ओम इति मम अंतकोळि सकल सकुटुंबाः क्षेमस्थैर्याः अभयाः श्री आयतल अभय आयुरारोग्यवृद्ध्यर्थं जन्म नक्षत्रवशात् जन्मरावशात् नाम नक्षत्रवशात् नाम रावशं संभविताः अताः बालाजी गोत्र नागराज